मुखं किमस्य कौ बाहो ब्राह्मणोऽस्य मुखमासीत् ऊरू तदस्य यद्वैश्यः चन्द्रमा मनसो जातः मुखादिन्द्रश्चाग्निश्च नाभ्या आसीदन्तरिक्षम् पद्भ्यां भूमिर्दिशश्रोत्रात् वेदाहमेतं पुरुषं महान्तम् सर्वाणि रूपाणि विचित्य धीरः दाता पुरस्ताद्यमुदा जहार तमेवं विद्वान् अमृत इह भवति यज्ञेन यज्ञमयजन्त देवाः ते हनाकं महिमानः सचन्ते अभ्यः सम्भूत पृथिव्यैरसाश्च तस्य त्वष्टा विददद्रूपमेति वेदाहमेतं पुरुषं महान्तम् तमेवं विद्वान् अमृत इह भवति प्रजापतिश्चरति गर्भे अन्तः तस्य धीराः परिजानन्ति योनिम् यो देवेभ्य आतपति पूर्वो यो देवेभ्यो जातः ऋचं ब्राह्मं जनयन्तः यस्त्वैवं ब्राह्मणो विद्यात् ह्रीश्च ते लक्ष्मीश्च पत्न्यो नक्षत्राणि रूपम् इष्टं मनिषाण सर्वन्मनिषाण विश्वन्नारायणं देवमक्षरं परमं प्रभुम् विश्वमेवेतं पुरुषस्तद्विश्वमुपजीवति नारायणं महाज्ञेयं विश्वात्मानं परायणम् नारायण परं ब्रह्म तत्त्वन्नारायण परः यच्च किञ्चिज्जगद्यस्मिन् दृश्यते श्रूयतेऽपि वा अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवम् अथो निस्यानि तस्यान्ते नाभ्यामुपरि तिष्ठति सन्ततगं शिलाभिस्तुलं भत्या कोशसन्निभम् तस्य मध्ये महानग्निर्विश्वाक्विर्विश्वतो मुखः सन्त
स्थापयति स्वन्देहमापादतलमस्तकम् नीलतो यतमध्यस्था विद्युल्लेखे वभास्वरा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः ऋचगुं सत्यं परं ब्रह्मा पुरुषं कृष्णपिङ्गलम् ॐ नारायणाय विद्महे वासुदेवाय धीमहि ॐ नारायणाय विद्महे वासुदेवाय धीमहि विष्णोर्नुगं वीर्याणि प्रवोचं यः पार्थिवानि विममे रजागुंसि यो अस्कबायदुत्तरगं सदत्तं विचक्रम तेजोरुगायो विष्णोरराटमसि विष्णो पृष्ठमसि विष्णोऽस्न्यप्रेस्त विष्णोऽस्योरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा नरो यत्र देवयवो मदन्ति विष्णोः पदे परमे मध्ववुत्सः मृगो न भीमः कुचरो गिरिष्ठः अधिक्षियन्ति भुवनानि विश्वा न ते महित्वमन्वश्नुवन्ति परमस्य वित्से क्षेत्राय विष्णुर्मनुषे दशस्यन् उरुक्षितिगुं सुजनिमाचकार विचक्रमे शतर्चसं महित्वा त्वेषग्गस्य स्थविरस्य नाम पृथिव्या सप्तधामभिः समूढमस्य पागुं सुरे ततो धर्माणि धारयन् इन्द्रस्य युज्यः सखा दिवि वचक्षुरा दत्तम् विष्णोर्यत्परमं पदम् ॐ नारायणाय विद्महे वासुदेवाय धीमहि ॐ नारायणाय विद्महे वासुदेवाय धीमहि अत पुरुषो ह वै नारायणो कामयत प्रजा सृजेयेति मनः सर्वेन्द्रियाणि च स्थिरापः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणादिन्द्रो जायते नारायणाद्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दागुंसि नारायणे प्रवर्तन्ते अथ नित्यो नारायणः
शिवश्च नारायणः या वा पृथिव्यौ च नारायणः दिशश्च नारायणः अधश्च नारायणः नारायण ये वेदगं सर्वं निष्कलो निरञ्जनो निर्विकल्पो निराख्यात शुद्धो देव एको नारायणः य एवं वेद ओमित्यग्रे व्याहरेत् नारायणायित्युपरिष्टात् नम इति द्वे अक्षरे एतद्वै नारायणस्याष्टाक्षरं पदम् अनवब्रवः सर्वमायुरेति तथोऽमृतत्वमश्नुते तथोऽमृतत्वमश्नुत इति प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपं तानेकदा समुपरत्तते ततोमिति ॐ नमो नारायणायेति मन्त्रोपासकः तदितरं परं पुण्डरीकं विज्ञानघनं ब्रह्मण्यो देवकीपुत्रो ब्रह्मण्यो मधुसूदनो कारणरूपमकार परब्रह्मो सायमधीयानो दिवसकृतं पापं नाशयति सर्ववेदपारायण पुण्यं लभते य एवं वेद सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवोद्भवाय नमः अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणोऽधिपतिः ब्रह्मा शिवो मे अस्तु सदा शिवो तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात् बलादाकर्ष्य मोहाय महामाया प्रयच्छति दारिद्र्यदुःखभयहारिणी का त्वदन्या सर्वोपकारकरणाय सदार्धचित्ता शरण्ये त्र्यंबके गौरी नारायणि नमोऽस्तुते सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तुते
भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोऽस्तुते त्वामाश्रितानान्न विपन्नराणां त्वामाश्रिताह्याश्रयतां प्रयान्ति एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनम् तन्नो श्रीकृष्णमारी प्रचोदयात् तन्नो श्रीकृष्णमारी प्रचोदयात् शन्नो भवत्वर्यमा शन्नो विष्णुरुक्रमः नमस्ते वा